श्रीहन्मत्कवचम् अस्मद्गुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः श्रीरामचन्द्रपरब्रह्मिणे नमः लक्ष्मीहैग्रीवाय नमः अस्य श्री हन्मत्कवचस्तोत्रमहामन्त्रस्य वसिष्ठा ऋषिः अनुष्टं चन्दः श्रीहनुमान्देवता मारुतात्म इति बीजम् अञ्जना अञ्जनासूनुरितिशक्तिः वायुपुत्र इति कीलकं श्रीहन्मत्प्रसादसिर्दर्दे जपे विनियोगः ध्यानम् अञ्जनानन्दनं वैरं जानकीशोकनाशनं कपिसमक्षहन्तारं वन्दे लङ्काभयङ्करं मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि ओ नमो भगवते श्रीविचित्रवीरहनुमते प्रलयकालनलप्रज्वलतवज्रदेहाय आञ्जनीगर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानवयक्षराक्षसग्रह बन्धनाय साकिनी, ढाकिनी कामिनी मोहिनी ब्रह्मराक्षसग्रह, चोराग्रह, मारीग्रह चोराग्रहमारीग्रहबन्धनाय यं ह्रीं ह्रीं आकर्षतु आगच्छतु आवेशय आवेशय मम हृदये प्रवेशय प्रवेशय स्फुरस्फुरसत्यं कथय कथय व्याघ्रमुखबन्धनाय सर्पमुखबन्धनाय नारीमुखबन्धनाय सभामुखबन्धनाय शत्रुमुखबन्धनाय लङ्काप्रसादभन्धनाय सर्वं जनं मे वसमानाय ॐ ह्री श्रीणाम् आकर्षय आकर्षय शत्रुन् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे के श्रीरामचन्द्राज्ञाय ज्ञापय ज्ञापय मम शत्रुनिरसनं कार्यसिद्धिं ह्रीं कुरु कुरु ह्रीं ह्रीं ह्रूं ह्रीं ह्रैं ह्रों ह्रौं ह्राः हुं फट् श्रीविचित्र वीरहनुमान् मम शत्रिन् भस्मीं कुरु कुरु हन हन हुं फट् नमः मूलमन्त्रः ॐ श्रीं ह्रीं क्लीं मर्कटाय श्रीरामदूताय नमो नमः श्रीसीतारामचन्द्रकटाक्षप्राप्तिरस्तु